अथ चतुर्थः सर्गः। ततः प्रहृष्टो हनुमान् कृत्यवानिति तद्वचः श्रुत्वा मधुरभावम् च सुग्रीवम् मनसा गतः। भाव्यो राज्यागमस्तस्य सुग्रीवस्य महात्मनः। यदयम् कृत्यवान् प्राप्तः कृत्यम् चैतदुपागतम्। ततः परमसम्हृष्टो हनूमान् प्लवगोत्तमः। प्रत्युवाच ततो वाक्यम् रामम् वाक्यविशारदः। किमर्थम् त्वम् वनम् घोरम् पम्पाकाननमण्डितम् आगतः सानुजो दुर्गम् नानाव्यालमृगायुतम्। तस्य तद्वचनम् श्रुत्वा लक्ष्मणो रामचोदितः। आचचक्षे महात्मानम् रामम् दशरथात्मजम्। राजा दशरथो नाम द्युतिमान् धर्मवत्सलः। चातुर्वर्ण्यम् स्वधर्मेण नित्यमेवाभिपालयन्। न द्वेष्टा विद्यते तस्य स तु द्वेष्टि न कञ्चन। स तु सर्वेषु भूतेषु पितामह इवापरः। अग्निष्टोमादिभिर्यज्ञैरिष्टवानाप्तदक्षिणैः। तस्यायम् पूर्वजः पुत्रो रामो नाम जनैः श्रुतः। शरण्यः सर्वभूतानाम् द्युतिर्निर्देशपारगः। ज्येष्ठो दशरथस्यायम् पुत्राणाम् गुणवत्तरः। राजलक्षणसंयुक्तः संयुक्तो राज्यसम्पदा। राज्याद्भ्रष्टो मया वस्तुम् वने सार्धमिहागतः। भार्यया च महाभागसीतयानुगतो वशी। दिनक्षये महातेजाः प्रभयेव दिवाकरः। अहमस्यावरो भ्राता गुणैर्दास्यमुपागतः। कृतज्ञस्य बहुज्ञस्य लक्ष्मणो नाम नामतः। सुखार्हस्य महार्हस्य सर्वभूतहितात्मनः। ऐश्वर्येण विहीनस्य वनवासे रतस्य च। रक्षसापहृता भार्या रहिते कामरूपिणा। तच्च न ज्ञायते रक्षः पत्नी येनास्य वाहृता। धनुर्नामदितेः पुत्रः शापाद्राक्षसताम् गतः। आख्यातस्तेन सुग्रीवः समर्थो वानराधिपः। स ज्ञास्यति महावीर्यस्तव भार्यापहारिणम्। एवमुक्त्वा धनुस्वर्गम् भ्राजमानो दिवङ्गतः। एतत्ते सर्वमाख्यातम् याथा तथ्येन पृच्छतः। अहम् चैव च रामश्च सुग्रीवम् शरणम् गतौ। एष दत्त्वा च वित्तानि प्राप्य चानुत्तमम् यशः। लोकनाथः पुरा भूत्वा सुग्रीवम् नाथमिच्छति। सीता यस्य स्नुषा चासीच्छरण्यो धर्मवत्सलः। तस्य पुत्रः शरण्यस्य सुग्रीवम् शरणम् गतः। सर्वलोकस्य धर्मात्मा शरण्यः शरणम् पुरा। गुरुर्मे राघवः सोऽयम् सुग्रीवम् शरणम् गतः। यस्य प्रसादे सततम् प्रसीदेयुरिमाः प्रजाः। स रामो वानरेन्द्रस्य प्रसादमभिकाङ्क्षते। येन सर्वगुणोपेताः पृथिव्याम् सर्वपार्थिवाः। मानिताः सततम् राज्ञा सदा दशरथेन वै। तस्यायम् पूर्वजः पुत्रस्त्रिषु लोकेषु विश्रुतः। सुग्रीवम् वानरेन्द्रम् तु रामः शरणमागतः। शोकाभिभूते रामे तु शोकार्ते शरणम् गते। कर्तुमर्हति सुग्रीवः प्रसादम् सह यूथपैः। एवम् ब्रुवाणम् सौमित्रिम् करुणम् साश्रुपातनम्। हनूमान् प्रत्युवाचेदम् वाक्यम् वाक्यविशारदः। ईदृशा बुद्धिसम्पन्ना जितक्रोधा जितेन्द्रियाः। द्रष्टव्या वानरेन्द्रेण दिष्ट्या दर्शनमागताः। स हि राज्याच्च विभ्रष्टः कृतवैरश्च वालिना। कृतदारो वनेत्रस्तो भ्रात्रा विनिकृतो भृशम्। करिष्यति स साहाय्यम् युवयोर्भास्करात्मजः। सुग्रीवः सह चास्माभिः सीतायाः परिमार्गणे। इत्येवमुक्त्वा हनुमान् श्लक्ष्णम् मधुरया गिरा। बभाषे साधु गच्छावः सुग्रीवमिति राघवम्। एवम् ब्रुवन्तम् धर्मात्मा हनूमन्तम् स लक्ष्मणः। प्रतिपूज्य यथा न्यायमिदम् प्रोवाच राघवम्। कपिः कथयते हृष्टो यथायम् मारुतात्मजः। कृत्यवान् सोऽपि सम्प्राप्तः कृतकृत्योऽसि राघव। प्रसन्नमुखवर्णश्च व्यक्तम् हृष्टश्च भाषते। नानृतम् वक्ष्यते वीरो हनूमान् मारुतात्मजः। ततः स सुमहाप्राज्ञो हनूमान् मारुतात्मजः। जगामादाय तौ वीरौ हरिराजाय राघवौ। भिक्षुरूपम् परित्यज्य वानरम् रूपमास्थितः। पृष्ठमारोप्य तौ वीरौ जगामकपिकुञ्जरः। स तु विपुलयशाः कपिप्रवीरः पवनसुतः कृतकृत्यवत् प्रहृष्टः। गिरिवरमुरुविक्रमः प्रयातः स शुभमतिः सह रामलक्ष्मणाभ्याम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे चतुर्थः सर्गः।